आं महोदय। आं महोदय। महोदय। एवं वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। भवतां पाठ्यक्रमे पत्रद्वयमस्ति। प्रथमा विभक्तितः आरभ्य चतुर्थी विभक्तिं यावत् एकं पत्रं, पंचमी विभक्तितः आरभ्य सप्तमी विभक्तिं यावत् द्वितीयं पत्रम् इति। तत्र प्रथमपत्रस्य किञ्चित् आरम्भानन्तरं द्वितीयं पत्रं भवतु इति धिया आदितः आरभ्य इयं कक्षा न स्वीकृता। किञ्चित् विलम्बेन इयं कक्षा अतः आरब्धा यतोहि कारकप्रकरणस्य किञ्चित् ज्ञानम् आदौ भवेत्। यतोहि तस्मात् अग्रिमः अयं भागः भवति इति हेतोः इदं द्वितीयं पत्रं किञ्चित् विलम्बेन आरब्धमस्ति। अपादानप्रकरणम् अनन्तरं षष्ठी विभक्तिप्रकरणम् अनन्तरम् अधिकरणप्रकरणम् इति अस्मिन् पत्रे विषयत्रयमस्ति, प्रकरणत्रयमस्ति। अपादानप्रकरणे ध्रुवमपाये अपादानम् इति सूत्रात् आरभ्य विभाषा कृञि इति अधिकरणप्रकरणे अन्तिमं सूत्रं तावत्पर्यन्तम् इदं पत्रं वर्तते। भवतां पाठ्यक्रमे वैयाकरणसिद्धान्तकौमुद्याः अनुसारं प्रत्येकं पंक्तिशः वयम् अध्ययनं कुर्मः। कौमुद्याम् एकापि पंक्तिः यथा न त्यज्येत तथा एकैकं पदमपि पंक्तिमपि स्वीकृत्य वयम् अध्ययनं कुर्मः, येन सम्पूर्णकारकप्रकरणस्य अध्ययनं भवति। तत्र किम् अस्ति, के विषयाः सन्दर्भानुसारम् आगताः, एतत् सर्वमपि वयं क्रमेण पठामः। अपादानकारकम् अथवा पंचमी विभक्ति प्रकरणम् इति प्रथमः विषयः। तत्र अपादानं कारकं पंचमी विभक्तिः इति विषयद्वयमस्ति। अनयोः कः सम्बन्धः, अपादानकारकस्य पंचमी विभक्तेश्च कः सम्बन्धः इति चेत् विभक्तेः अर्थः कारकं भवति, पंचमी विभक्तेः अर्थः अपादानकारकं भवति, अथवा अपादानकारके अर्थे पंचमी विभक्तिः भवति। एवं रूपेण अपादानकारकस्य पंचमी विभक्तेश्च परस्परं सम्बन्धः। एवं सर्वत्रापि सर्वेषु कारकेषु अयमेव प्रकारः। कर्मणि कारकेऽपि द्वितीया विभक्तिः, अतः द्वितीया विभक्तेः अर्थः कर्मकारकं, कर्मणि कारके अर्थे द्वितीया विभक्तिः इति यथा भवन्तः पठन्तः सन्ति
तथैव अपादानकारकेऽपि वर्तते। अपादानम् इत्युक्ते किम् इति अग्रे पठामः। कौमुद्यां प्रथममेव सूत्रमस्ति ध्रुवमपायेपादानम्। ध्रुवमपायेपादानम् इति सूत्रम्। अष्टाध्याय्यां पाणिनेः अष्टाध्याय्यां प्रथमाध्यायस्य चतुर्थपादे चतुर्विंशतितमं सूत्रं 1424 इति अस्य सूत्रस्य संख्या विद्यते। अपादानकारकम् अस्ति चेत् का विभक्तिः भवति इति चेत् पंचमी विभक्तिः भवति। तदर्थम् अष्टाध्याय्यां सूत्रमस्ति अपादाने पंचमी इति। तस्य सूत्रस्य संख्या वर्तते 2328। द्वितीयाध्याये अष्टाध्याय्याः द्वितीयाध्याये तृतीयपादे अष्टाविंशतितमं सूत्रं भवति। ध्रुवोपाये अपादानम् इति प्रथमाध्याये वर्तते सूत्रम्। अपादाने पंचमी इति द्वितीयाध्याये वर्तते। ध्रुवोपाये अपादानम् इति सूत्रं कारके इत्यधिकारे वर्तते। अपादाने पंचमी इति सूत्रम् अनभिहिते इत्यधिकारे वर्तते। एवं अनयोः भिन्नः अधिकारः वर्तते। अपादानम् इति संज्ञा, अपादाने पंचमी इति पंचमी विभक्तिः। अतः पंचमी विभक्तिः कदा भवति इति जिज्ञासा यदि भवति तर्हि अपादानकारकं ज्ञातव्यम्। अपादानकारकम् अस्ति चेत् पंचमीं विभक्तिं वयं कर्तुं शक्नुमः। अतः पंचमी विभक्तिः ज्ञातव्या चेत् अपादानकारकं ज्ञातव्यम्। अपादानकारकम् अस्ति चेत् पंचमी विभक्तिः भवति इति एवं रूपेण परस्परं कारकस्य विभक्तेश्च सम्बन्धः वर्तते। सर्वत्रापि एवमेव कारकसंज्ञा अनन्तरं कारके अर्थे विभक्तिः। तत्र अनुक्ते कर्तरि, अनुक्ते कर्मणि, अनुक्ते संप्रदाने इति सर्वत्र अनभिहिते इति वर्तते अधिकारः। द्वितीयाप्रकरणे भवद्भिः पठितं स्यात्। अपादानं नाम किम् इति चेत् अपादीयते अस्मात् इति अपादानम्। अपादीयते नाम ततः स्वीक्रियते, ततः आद्रियते, ततः निष्कास्यते, ततः पृथक् क्रियते इति तस्य अर्थः। यस्मात् पृथक् भवति, यस्मात् पृथक् क्रियते तस्य अपादानम् इति व्यवहारः। अपादीयते अस्मादिति अपादानम् इति अन्वर्थसंज्ञा इयं भवति। इदानीं वैयाकरणसिद्धान्तकौमुद्यां ध्रुवमपाये अपादानम् इत्यत्र किम् उक्तं तत् मूलम् इत्यनेन पीपीटी मध्ये प्रदर्शितमस्ति। कौमुद्यां 586 सूत्रसंख्या, तत्र वृत्तिः लिखिता। वृत्तिः इत्युक्ते सूत्रस्य अर्थः भट्टोजिदीक्षितेन कौमुद्यां लिखितः। कः? अपायः विश्लेषः, तस्मिन् साध्ये ध्रुवम् अवधिभूतं कारकम् अपादानं स्यात् इति। अपायः इत्युक्ते विश्लेषः इत्यर्थः। सूत्रे ध्रुवम् अपाये अपादानम्
इति पदत्रयमस्ति। ध्रुवम् अपाये अपादानम्, ध्रुवमपाये पादानम् इति सन्धिसहितं तत्र लिखितमस्ति। अपाये अपादानम् इत्यत्र पूर्वरूपसन्धिः अस्ति। एङः पदान्तादति इति सूत्रेण पदान्ते एङः, पदान्ताद् एङः अतिपरे पूर्वरूपमेकादेशः स्यादिति पूर्वरूपसन्धिः वर्तते। अतः एस् इति अवग्रहचिह्नं लिखितमस्ति। ध्रुवम् अपाये अपादानम्। अपायः इत्युक्ते कः? विश्लेषः, विभागः इत्यर्थः। अपाये इति सप्तमी विभक्तौ वर्तते। अपायः अपायो अपायः अपाये इति। ध्रुवम् इति अकारान्त नपुंसकं पदं प्रथमा विभक्तौ वर्तते। अपादानम् इत्यपि प्रथमा विभक्तौ नपुंसकं विद्यते। इदं संज्ञासूत्रम्, अपादानकारक संज्ञाविधायकम् एतत् सूत्रम्। संज्ञा अस्ति चेत् संज्ञि किम् इति चेत् ध्रुवम्। संज्ञा संज्ञिनौ शब्दौ समानविभक्तौ भवतः। अपादानम् इति प्रथमा विभक्तौ अस्ति, संज्ञावाचकं पदम्। एवमेव ध्रुवम् इति संज्ञिवाचकं पदं प्रथमा विभक्तौ वर्तते। एवं संज्ञा संज्ञि पदसत्वात् संज्ञा संज्ञि संबंधबोधकं सूत्रं संज्ञासूत्रं भवति। अत्र अपादानम् इति संज्ञा, ध्रुवम् इति संज्ञि, अतः एतत् सूत्रं संज्ञासूत्रं भवति इति तात्पर्यम्। अपायः इत्युक्ते विभागः, विश्लेषः इत्यर्थः। तस्मिन् साध्ये ध्रुवम् अवधिभूतं कारकम् अपादानं स्यात् इति सूत्रस्य अर्थः लिखितः। ध्रुवम् इत्युक्ते किम्? ध्रुवं नाम अवधिभूतम् इत्यर्थः। ध्रुवम् इत्युक्ते स्थिरम् अथवा अस्थिरम् इति तात्पर्यम्। ध्रुवम् इति पदेन वयं व्यवहारे स्थिरम् इति चिन्तयामः, परन्तु प्रकृतसूत्रे ध्रुवम् इत्युक्ते स्थिरमपि भवति अस्थिरमपि भवति। अतः अवधिभूतम् इति ध्रुवशब्दस्य अर्थः भट्टोजिदीक्षितेन अर्थे लिखितः, सूत्रस्य अर्थे लिखितः। अतः अपायः विश्लेषः, तस्मिन् अपाये साधनीये यत् ध्रुवं वर्तते, यत् अवधिभूतं वर्तते, तत् कारकम् अपादानं भवति। अवधिभूतकारकं यद्वर्तते तद् अपादानं भवति। कारकं किम् इति भवन्तः जानन्त्येव, पुनः वक्तव्यं नास्ति। क्रियाजनकं, क्रियां यत् करोति, उत्पादयति, निष्पादयति, तदेव कारकम्। अत्र अवधिभूतं यत् कारकं विद्यते, यस्य वयम् अपादानसंज्ञां कथयामः, तदपि क्रियाजनकं वर्तते इति कारणेन तदपि कारकम्। अतः यदि विभागः कस्माच्चित् अथवा कयोश्चित् पदार्थयोः यदि विभागः साधनीयः, तयोर्मध्ये यत् अवधिभूतं तत्त्वं विद्यते, अवधिभूतः पदार्थः विद्यते, तस्य कारकसंज्ञा भवति, तच्च कारकम् अपादानं भवति इत्यर्थः। आदौ क्रियाजनकस्य कारकसंज्ञा भवति, तस्य कारकस्य अपादानसंज्ञा भवति इति तत्र वाक्यद्वयं लिखितं। विभागे साधनीये यत् अवधिभूतं वर्तते तत् कारकं भवति, तच्च कारकम् अपादानं भवति इति तत्र वाक्यद्वयं लिखितमस्ति। तस्य आशयः अयमेव, यत्र कुत्रापि द्वयोः पदार्थयोः यदि विभागः साधनीयः, विभागः प्रतिपादनीयः, तयोर्मध्ये
अवधिभूतः कश्चन पदार्थो भवति, तस्य अपादानसंज्ञा भवति, तस्य कारकस्य अपादानसंज्ञा भवति। यतोहि विभागः द्विष्ठः, विभागः अथवा संयोगः द्विष्ठः भवति। द्विष्ठः नाम विभागो वा संयोगो वा एकस्मिन् न भवति, तत्र द्वौ पदार्थौ अवश्यं भवेताम्। विभागनिमित्तं वा संयोगनिमित्तं वा द्वयोः पदार्थयोः आवश्यकता वर्तते। अतः तर्हि विभागः कुतः? द्वयोः पदार्थयोः एकवारं किञ्चित् नेट्वर्क् मध्ये गतं। श्रूयते वा इदानीं? श्रूयते महोदय। एवमेव। आं महोदय। विभागः अथवा संयोगः द्वयोः भवति, द्वयोः पदार्थयोः भवति इति कृत्वा कस्मात् विभागः भवति तर्हि इति सन्देहे एकम् उदाहरणं वदामि। वृक्षात् पर्णं पतति इति व्यवहारे वयं प्रयोगं कुर्मः, शृणुमः। विभागः पत्रस्यापि भवति, नाम पर्णस्यापि भवति, वृक्षस्यापि भवति। यतोहि विभागशब्दस्यैव सः अर्थः, शब्दशक्तिस्वभावः सः। तत्र कस्य अपादानसंज्ञा भवति? विभागस्य द्विष्ठत्वात् द्वयोः भवितुं तु न शक्यते। तर्हि कस्य कारकस्य अपादानसंज्ञा भवति इति चेत् ध्रुवम् इति पदस्य अर्थः अवगन्तव्यः। अवधिभूतं यद्वर्तते, द्वयोः विभजनीययोः पदार्थयोः मध्ये यत् अवधिभूतं वर्तते तस्य अपादानसंज्ञा भवति, तद् अपादानकारकं भवति इत्यर्थः। प्रकृते पत्रस्यापि विभागो भवति, वृक्षस्यापि विभागो भवति। अतः एव खलु द्वयोः पृथग्भावः भवति, संयोगात् विभागो भवति। इदानीं पत्रं वृक्षे नास्ति, यतोहि पतति खलु। तर्हि पत्रस्य वृक्षस्य च मध्ये अवधिभूतं किम् इति चेत् पत्रं न, वृक्षः एव। यतोहि वृक्षः आदौ वा पत्रम् आदौ वा इति चेत् वृक्षः आदौ वर्तते, वृक्षे पत्रम् आसीत्। अतः वृक्षः इति पत्रस्य अवधिभूतः पदार्थः, अवधिभूतं कारकं भवति। यतोहि तस्मात् वृक्षात् इदानीं पत्रं विभक्तं भवति, पृथक् भवति। अतः द्वयोः नाम वृक्षपत्रयोः विभागे सत्यपि अवधिभूतं तावत् वृक्षः एव भवति, न तु पत्रम्। अन्यदुदाहरणं वदामि। रामः कोशात् धनं ददाति, रामः कोशात् धनं ददाति। कोशे इदानीं धनमस्ति, धनं ददाति तर्हि निष्कासयति, निष्कास्य ददाति। कोशात् धनं ददाति अथवा स्वीकरोति यत्किमपि, तर्हि धनं कुत्र आसीत्? कोशे। अतः कोशः अवधिभूतः भवति, यतोहि तस्मात् इदानीं विभागः। अतः संयोगपूर्वकः विभागः यत्र भवति तत्र यतः विभागः, यस्मात् पदार्थात् वियोगः, अपायः, विश्लेषः, विभागः भवति, तस्य
अवधिभूतस्य ध्रुवस्य कारकस्य अपादानसंज्ञा भवति इति तात्पर्यम्। तत्र ध्रुवम् इति पदस्य अर्थद्वयं पूर्वमुक्तं, स्थिरम् अथवा अस्थिरम् इति। तदुभयमपि अवधिभूतं भवति। उदाहरणं पश्यामः तदा ज्ञायते। स्थिरस्य उदाहरणमस्ति बालकः ग्रामात् आयाति। अस्थिरस्य उदाहरणमस्ति बालकः धावतः अश्वात् पतति इति। अत्र ग्रामः स्थिरः, अश्वः अस्थिरः। यतोहि ग्रामः तत्रैव भवति। यथा वृक्षात् पत्रं पतति इति वर्तते, वृक्षः तत्रैव भवति, पत्रं पतति। अत्र ग्रामः तत्रैव भवति, परन्तु बालकः आगच्छति। अतः बालकग्रामयोः विभागे अवधिभूतम् अत्र स्थिरम्, अवधिभूतम् अत्र स्थिरं विद्यते। यतोहि ग्रामः न आगच्छति, ग्रामः यत्र अस्ति तत्रैव भवति, बालकः आगच्छति। अतः ग्रामः इति ध्रुवम् अवधिभूतं कारकम्। आगच्छति इत्युक्ते कुतः आगच्छति, कस्मात् प्रदेशात् आगच्छति इति प्रश्ने बालकः ग्रामात् आगच्छति इति उत्तरम्। एवमेव धावतः अश्वात् पतति इत्यत्र अश्वः धावन् वर्तते, तस्मात् बालकः पतति इति। अश्वः अत्र न स्थिरः, अश्वः एकत्र न स्थितः, धावन् वर्तते। अतः अश्वः अत्र अस्थिरः, अस्थिरः अपि अवधिभूतः भवति, ध्रुवः भवति। अतः तत् कारकमपि अपादानं भवति। तस्य विशेषणं यत्किमपि अस्ति तस्यापि अपादानसंज्ञा भवति। अपादानं भवति चेत् का विभक्तिः इति चेत् अपादाने पंचमी इति सूत्रम्। अनुक्ते अपादाने पंचमी स्यात्। कारकम् अनुक्तं चेत्, अपादानकारकम् अनुक्तं चेत् पंचमी विभक्तिः भवति। तत्र प्रथमम् उदाहरणं दत्तं ग्रामात् आयाति इति। मूले नाम कौमुद्यां तत्र बालकः ग्रामात् आयाति इति स्वीकुर्मश्चेत्, ग्रामात् नाम ग्रामशब्दः अपादानं भवति। यतोहि बालकग्रामयोः विभागे साधनीये अवधिभूतं कारकं ग्रामः भवति। यतोहि तस्मात् पदार्थात् बालकस्य वियोगः जायते। विभागस्तु द्वयोः भवति, तथापि तयोर्मध्ये यद् अवधिभूतं, यत् ध्रुवं, यत् स्थिरं, तस्य अपादानसंज्ञा भवति इति कथनेन ग्रामशब्दः अपादानसंज्ञां प्राप्नोति। अत्र क्रियाजनकत्वं कथम् इति चेत् आगच्छति, कस्मात् आगच्छति, ग्रामात् आगच्छति इति ग्रामशब्दार्थस्य आगमनक्रियायाम् अन्वयः अस्ति। अतः आगमनक्रियां जनयति ग्रामः। बालकः आयाति, ग्रामात् आयाति, एवं रूपेण एतेषां तो अन्यान्यपि कारकाणि भवन्ति। प्रकृते कारकद्वयम्, एकं कर्तृकारकम्, एकम् अपादानकारकम् इति कारकद्वयम् अत्र प्रदर्शितम्। अतः आयाति, आगच्छति इति क्रियायां ग्रामपदार्थस्य अन्वयो भवति। अतः क्रियाजनकं कारकं भवति ग्रामः, ग्रामशब्दः। इदानीं ग्रामशब्दस्य अपादानसंज्ञा अस्ति। का विभक्तिः इति चेत् अपादाने पंचमी। अपादानकारकमस्ति चेत् अपादाने पंचमी विभक्तिः भवति। कदा? अनुक्ते अपादाने इति विशेषणम् उक्तम्। कर्मणि द्वितीया इत्यत्रापि भवद्भिः पठितम्, अनुक्ते कर्मणि द्वितीया स्यादिति। तद्वदत्रापि अनुक्ते अपादाने
पंचमी विभक्तिः भवति। केन अनुक्तम् अनुक्तम् अनभिहितं केन इति चेत् तिङ् क्रियापदेन इति चिन्तयन्तु। अत्र आयाति इत्युक्ते कः अर्थः? आता है, आगच्छति इत्यर्थः। कः आगच्छति? कः? बालकः। तर्हि बालकः इति कर्ता आगच्छति आयाति इति क्रियापदेन उक्तः। अतः आयाति इत्यत्र तिङ् प्रत्ययेन कर्ता उक्तः अस्ति। एकः उक्तः चेत् अपरं सर्वम् अनुक्तमेव। अत्र इदानीम् आयाति इति तिङ् प्रत्ययेन कर्ता उक्तः, तर्हि अपादानमनुक्तं, सम्प्रदानमनुक्तं, कर्मानुक्तं, करणमनुक्तं, अधिकरणमनुक्तं, सर्वमनुक्तं, सर्वं कारकमनुक्तमेव। एकम् उक्तं चेत् अन्यत् सर्वम् अनुक्तम्। अत्र प्रकृते इदानीम् आयाति इति क्रियापदे तिङ् प्रत्ययेन बालकः कर्ता उक्तः। यतोहि आयाति कः? बालकः। बालकः किं करोति? आयाति इति द्वयोः अभेदः सम्बन्धः, द्वयोः अन्वयः परस्परं भवति। अतः आयाति इति तिङ् प्रत्ययेन कर्ता उक्तः अस्ति, तर्हि अपादानं कारकम् अनुक्तम्। अनुक्तं चेत् अनुक्ते अपादाने पंचमी भवति। अतः ग्रामात् इति जातम्। ग्रामात् आयाति। एतत् स्थिरस्य उदाहरणं, यतोहि ग्रामः स्थिरः। अस्थिरस्य उदाहरणं दत्तं, धावतः अश्वात् पतति। बालकः धावतः अश्वात् पतति इति। यतोहि अश्वः न स्थिरः, अश्वः धावन् वर्तते, अतः अश्वः अस्थिरः वर्तते, तथापि अवधिभूतं कारकं विद्यते। यतोहि बालकः पतति। कस्मात् पतति? अश्वात् पतति। अश्वः किं कुर्वन् अस्ति इत्युक्ते धावन् वर्तते। धावन् अश्वः इति अश्वस्य विशेषणमस्ति धावन् इति। अतः विशेष्यं यस्मिन् लिङ्गे यस्मिन् वचने यस्याञ्च विभक्तौ वर्तते, विशेषणमपि तथैव भवति। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि इति उक्तम्। अतः अश्वादिति विशेष्यं, धावतः इति विशेषणम्, अतः द्वयोरपि पंचमी विभक्तिः भवति इति तात्पर्यम्। एवं अवधिभूतम् इत्यस्य, ध्रुवम् इत्यस्य स्थिरम् अथवा अस्थिरम्। अपाये यदुदासीनं चलं वा यदि वा चलं ध्रुवमेवा तदावेशात् तदपादानमुच्यते इति वाक्यपदीयेपि उक्तमस्ति। अतः चलं वा अचलं, स्थिरं वा अस्थिरं, तत्र अपादानसंज्ञा भवति इति तात्पर्यम्। तत्र दलप्रयोजनमपि उक्तं। कारकं किं? वृक्षस्य पर्णं पतति इति। तद् पश्यामः। तत्र एकं चित्रं प्रदर्शितं। स्थिरं बालकः ग्रामात् आयाति। यतोहि ग्रामः तत्रैव वर्तते, बालकः आगच्छन् वर्तते, अतः ग्रामः इति स्थिरः, नाम स्थिरं कारकं भवति। बालकः धावतः अश्वात् पतति इत्यत्र अश्वः अस्थिरः, बालकः अथवा मनुष्यः पतन् वर्तते। एतद् अस्थिरस्य उदाहरणं भवति। एवं रूपेण कोष्ठकम् अस्ति। ध्रुवम् इत्युक्ते स्थिरम् अथवा अस्थिरम्। स्थिरस्य उदाहरणं ग्रामात् आयाति, अस्थिरस्य उदाहरणं धावतः अश्वात् पतति। कुड्यात् पतति, भित्तेः पतति, यानात् पतति, गच्छतः यानात् पतति इति चेत् अस्थिरं। यानं स्थितमस्ति, तस्मात् पतति चेत् अस्थिरं भवति, स्थिरं भवति। अतः यदि कापि क्रिया तत्र चलति तर्हि अस्थिरं, कापि क्रिया नास्ति तथैव स्थितमस्ति तर्हि अस्थिरम्
एवं रूपेण स्थिरम् अस्थिरञ्च वयम् अवगन्तुं शक्नुमः। व्यावहारिकम् उदाहरणं दृष्ट्वा अवगन्तुं शक्नुमः किं स्थिरं किम् अस्थिरम् इति। एवमेव कानिचन उदाहरणानि अपि तत्र प्रदर्शितानि। पर्णं वृक्षात् पतति, पिता आपणात् तण्डुलान् आनयति, माता वित्तकोशात् धनम् आनयति, बालकः विद्यालयात् गृहम् आगच्छति, प्रवासी चलतः यानात् पतति। एतत् अस्थिरस्य। वैमानिकः उड्डयमानात् विमानात् कूर्दते, कूदता है इति। एवं रूपेण कानिचन उदाहरणानि तत्र प्रदत्तानि। कारकं किम् इति एकं दलप्रयोजनम् उक्तम्। अवधिभूतं कारकम् अपादानं स्यात् इति उक्तम्। कारकम् इति किमर्थम् इति चेत् वृक्षस्य पर्णं पतति इत्यत्र वृक्षस्य अपादानसंज्ञा न भवति। वृक्षसम्बन्धि पर्णं पतति इत्यर्थः। कूर्दते इत्युक्ते कूर्दमाने क्रीडायाञ्च इति धातुः कूर्दते, कूदता है, जंपिंग, कूदता है, कूदना इति हिन्द्यां वदामः। उड्डयमानात् विमानात् कूर्दते इति एकं वाक्यं। वृक्षस्य पर्णं पतति, वृक्षसम्बन्धि पर्णं पतति इत्यर्थः। तावदेव। पर्णं पतति, किं सम्बन्धि पर्णं तत्? लतायाः वा वृक्षस्य वा इति प्रश्ने सति वृक्षस्य इति सम्बन्धमात्रं तत्र विवक्षितम्। विवक्षातः कारकाणि भवन्ति इति नियमः अस्ति। कारकत्वेन विवक्षा अस्ति चेत् कारकं भवति, अन्यथा सम्बन्धसामान्ये षष्ठी भवति। वृक्षस्य पर्णं पतति, वृक्षसम्बन्धि पर्णं पतति इति तात्पर्यम्। अत्र वृक्षशब्दस्य कारकत्वं नास्ति। वृक्ष का पत्ता गिरता है, पेड़ का पत्ता गिरता है, पेड़ से पत्ता गिरता है इति वदामः तर्हि वृक्षात् पर्णं पतति इति भवति। पेड़ का पत्ता गिरता है, पत्ता गिरता है, किसका पत्ता है? लता का या पेड़ का? तो पेड़ का पत्ता गिरता है इति यदि अर्थः विवक्षितः तदा वृक्षस्य पर्णं पतति इति वाक्यं भवति। तत्र वृक्षसम्बन्धि पर्णं पतति इति तात्पर्यम्। अतः वृक्षशब्दस्य कारकत्वं नास्ति। किमर्थम् इति चेत् वृक्षशब्दस्य साक्षात् क्रियायाम् अन्वयः नास्ति। वृक्ष का गिरता है इति भवति वा? वाक्यं न भवति। वृक्षस्य पतति इति साक्षात् सम्बन्धः नास्ति। पर्णं पतति अस्ति, वृक्षात् पतति इत्यपि वक्तुं शक्यते, परन्तु वृक्षस्य पतति इति वक्तुं न शक्यते। अतः वृक्षशब्दस्य पतति इति क्रियायाम् अन्वयः नास्ति। अतः वृक्षशब्दस्य कारकत्वं नास्ति। कारकम् इति वदामश्चेत् क्रियाजनकत्वं यस्य वर्तते तस्यैव कारकसंज्ञा भवति। प्रकृते ध्रुवम् अस्ति, अवधिभूतम् अस्ति इति कृत्वा अपादानकारकं वृक्षात् पतति इत्यादौ भवति। वृक्षस्य पर्णं पतति इत्यत्र सम्बन्धमात्रं विवक्षितं, न तु कारकत्वं विवक्षितम्। अतः वृक्षस्य पर्णं पतति इति वाक्यं भवति। यदि कारकत्वेन विवक्षा अस्ति तर्हि वृक्षात् पर्णं पतति इत्यत्र अपादानं भवति, अपादाने पञ्चमी भवति। यदि कारकत्वेन विवक्षा नास्ति, सम्बन्धमात्रं यदि विवक्ष्यते तर्हि वृक्षस्य पर्णं पतति इति वाक्यं भवति। एतदेव तत्र कारकम् इत्यस्य प्रयोजनम्। अतः दशरथस्य पुत्रः रामः अस्ति, दशरथस्य अस्ति इति न भवति। दशरथस्य पुत्रः अस्ति इति वाक्यं, पुत्रः अस्ति,
दशरथस्य अस्ति इति न भवति। तद्वत् अत्रापि वृक्षस्य पतति इति साक्षात् अन्वयः नास्ति। पर्णं पतति इति वृक्षस्य पर्णं पतति इति पर्णद्वारा एव अन्वयः। अतः क्रियाजनकत्वं नास्ति इति कृत्वा वृक्षशब्दस्य प्रकृतवाक्ये कारकत्वं नास्ति। अतः षष्ठीशेषे इति अग्रे वयं पठामः, तेन सूत्रेण षष्ठी विभक्तिः भवति इति तात्पर्यम्। अतः ध्रुवमपाये अपादानम् इति मुख्यं सूत्रं, प्रथमं सूत्रं। तेन अपादानसंज्ञा विधीयते। अपादानसंज्ञा अस्ति चेत् पंचमी विभक्तिः भवति इति संज्ञासूत्रमुक्तं, विभक्तिविधायकं सूत्रमपि उक्तम्। तत्र भर्तृहरिकारिकापि उक्ता। अपाये यदुदासीनं चलं वा यदि वा चलं ध्रुवमेवा तदावेशात् तदपादानमुच्यते इति। अपाये ध्रुवम् अवधिभूतं कारकम् अपादानं स्यादिति सूत्रस्य अर्थः यः उक्तः स एव अर्थः अस्याः कारिकायाः, अन्यत् किमपि नास्ति। एवञ्च कारकसंज्ञासूत्रं ध्रुवमपाये अपादानमिति, नाम अपादानकारकसंज्ञाविधायकं सूत्रं किम् इति यदि पृच्छन्ति ध्रुवमपाये अपादानम् इति वक्तव्यं। यतोहि साक्षात् तस्मिन् सूत्रे अपादानम् इति पदमस्ति। एवं पंचमी विभक्तिविधायकं सूत्रं किम् इति यदि पृच्छन्ति तर्हि अपादाने पंचमी इति वक्तव्यम्। एकम् उदाहरणमपि वयं श्लोके द्रष्टुं शक्नुमः। अथयन्तारमादिश्य धुर्यान् विश्रामयेति सः ताम् अवारोहयत्पत्नीं रथात् अवततार च इति रघुवंशस्य प्रथमसर्गे 54तमः श्लोकः अस्ति। तत्र दिलीपः पत्नीं सुदक्षिणाम् अवारोहयत्, अवतारितवान्, अनन्तरं स्वयम् अवततार इति अस्ति। ताम् अवारोहयत्, स्वयं तस्मात् रथात् अवततार, अवतीर्णवान् इति। रथात् अवतीर्णवान् दिलीपः, दिलीपः रथात् अवततार इति। दिलीपः रथात् अवततार। अत्र दिलीपरथयोः विभागः अस्ति। कस्मात् विभागः इत्युक्ते रथात्। अत्र रथः इति स्थिरः ध्रुवमस्ति, अतः अवधिभूतं कारकम् अपादानं भवति रथात् अवततार इति। एवमेव अयञ्च गगनात् कोऽपि तप्तचामीकराङ्गदः अवरोहति शैलाग्रं तडित्वानिव तोयदः इति। गगनात् अवरोहति इति वाक्यं रक्तवर्णेन लिखितं। गगनात् अवरोहति तोयदः, तोयदः मेघः, मेघः गगनात् अवरोहति इति आकाशात् अवरोहति नाम अवतरति इति तात्पर्यं। तर्हि गगनम् इति स्थिरम् अवधिभूतं कारकं, तस्य अपादानसंज्ञा भवति। अपादाने पंचमी विभक्तिर्भवति, अतः गगनाद् इति जातम्। एतद् विक्रमोर्वशीये नाटके वर्तते। एवं रूपेण किञ्चित् उदाहरणं, बहूनि उदाहरणानि लभ्यन्ते। तत् भवन्तः क्रमशः अध्येतुं शक्नुवन्ति, पठितुं शक्नुवन्ति। प्रकृतसूत्रे कापि जिज्ञासा अस्ति अथवा प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। ध्रुवमपाये अपादानम् अपादाने पंचमी इति सूत्रद्वयं सम्पन्नं। पुनः अपादानकारकविषये द्वितीयः नियमः आरभ्यते। तस्मात् पूर्वं कापि जिज्ञासा अस्ति चेत् भवन्तः प्रष्टुं शक्नुवन्ति। सर्वेपि शृण्वन्तः सन्ति खलु? अथवा निद्रा आगता? आं महोदय। कारकं श्रुत्वा श्रुत्वा निद्रा आगता वा? नास्ति खलु? न न न।
सर्वे अवगन्तुं शक्नुवन्ति, कस्यापि एवं क्लेशः अस्ति नाम न अवगम्यते, क्लेशः अस्ति इति तथा अस्ति चेत् अवश्यं प्रष्टुं शक्नुवन्ति। अस्य पदस्य कः अर्थः अथवा अत्र न ज्ञातम् इति वक्तुं शक्नुवन्ति। सरलेन संस्कृतेन एव अहं वदामि, सावधानतया वदामि। तथापि क्वचित् न अवगतं चेत् अवश्यं प्रष्टुं शक्नुवन्ति। महोदय, मम एकं प्रश्नः। हा हा अस्थिरः अवधिभूत उदाहरणे हा धावतः अश्वात् कश्चन पतति। अत्र धावतः अश्वः अस्थिरः, पतन् मनुष्यः अपि अस्थिरः। तयोः मध्ये कथं अश्वम् एव अपादानकारकं? तदेव उक्तं खलु, अवधिभूतम् इति अस्ति खलु। अवधिभूतम् इत्युक्ते इदानीं पश्यतु, पतनात् पूर्वं बालकः कुत्र आसीत्? अश्वे उपविष्टवान् आसीत् खलु। तर्हि अश्वे अथवा अश्वबालकयोः संयोगः आसीत्, संयोगपूर्वकः विभागः अस्ति। नाम आदौ बालकः पतनात् पूर्वम् अश्वेव उपविष्टवान् आसीत्। तर्हि इदानीम् अश्वः पृथग्भूतः वा बालकः पृथग्भूतः वा इति चेत् बालकः ततः पतितवान्, अश्वः न पतितवान्। अश्वः धावन् अग्रे गच्छति, अश्वः धावन् वर्तते। पतति इति क्रियापदमस्ति। कः पतति? अश्वः पतति वा बालकः पतति वा इति चेत् विवक्षितं वाक्यमस्ति, बालकः पतति। तर्हि पतनात् पूर्वं बालकः संयुक्तः आसीत् अश्वे। अतः अश्वबालकयोः संयोगः आसीत् पूर्वम्। इदानीं विभागः वक्तव्यः अस्ति, विभागः जातः अस्ति, जायमानः अस्ति। तस्मिन् सन्दर्भे कस्मात् अवधिभूतम् इत्यस्य एवं चिन्तयन्तु, कस्मात् इति। बालकात् अश्वः पतति वा अथवा अश्वात् बालकः पतति वा इति यदि व्यवहारे चिन्तयामः, तत्र अवधिभूतं यद्वर्तते, अवधिभूतः अश्वः एव भवति, न तु बालकः। यतोहि तस्मादेव विभागः भवति। द्वयोः विभागः अस्ति, सत्यं। बालकस्यापि विभागः भवति, अश्वस्यापि विभागः भवति। यतोहि विभाग इति शब्दस्य स एव अर्थः, पृथग्भावः इति। तर्हि तत्र पृथग्भावे कस्मात् आदौ विभागो भवति इति चेत् अश्वात् बालकस्य विभागः जायमानः अस्ति। यतोहि अश्वे बालकः उपविष्टवान् आसीत्। बालके यदि अश्वः उपविष्टः तर्हि वक्तुं शक्यते, इदानीं बालकस्य उपरि शिरसि अथवा हस्ते वा क्रीडनकं, खिलौना, बोम्मलु तेलुगु भाषायां। तर्हि क्रीडनकम् अश्वः अस्ति, क्रीडनकरूपः अश्वः, सः पतति। तदा बालकात् अश्वः पतति अथवा बालकस्य हस्तात् अश्वः पतति इति वक्तुं शक्यते। परन्तु इदानीं धावतः अश्वात् पतति इत्यत्र अश्वः स्वकीयकार्यं कुर्वन् अस्ति, धावन् वर्तते। कदाचित् वेगेन धावन् अस्ति, बालकः पतितः अथवा पतन् अस्ति, पतति। तस्मिन् सन्दर्भे अश्वात् पतति इत्येव भवति, न तु बालकात् पतति इति। अवगतं वा? एवं वृक्षात् पर्णम् इत्यत्रापि तथैव समानं। वृक्षे पर्णमस्ति, इदानीं वृक्षात् पर्णं पृथक् भवति। तत्र वृक्षात् पर्णं पतति इति भवति वा, पर्णात् वृक्षः पतति इति भवति वा इति चेत् संयोगपूर्वकविभागः
इति ज्ञातव्यम्। आदौ पर्णस्य संयोगः वृक्षे आसीत्। वृक्षः तत्रैव अस्ति खलु। वृक्षः स्वकीयकार्यं कुर्वन् अस्ति, सः स्थितः। तस्मात् पृथक् भवति कः? पर्णं खलु। अतः वृक्षात् पर्णं पतति इत्येव भवति, न तु पर्णात् वृक्षः। संयोगपूर्वात् संयोगपूर्वं यत् विभजति तत् अपादानकारकं स्वीकरोति। सत्यम्। एवं चेत् किमर्थम् अवधिभूतम् इति पृच्छ्यते? संयोगपूर्वकम् इति नाम अवधिपूर्वं न खलु? अवधिभूतम् इत्युक्ते सीमाप्रदेशः इति चिन्तयतु। सीमाप्रदेशः, विभागस्य सीमा का इत्युक्ते वृक्षात् पर्णं पतति इत्यत्र वृक्षः। यतोहि अस्तु महोदय, बार्डर् अथवा एकः पदार्थः, पर्णस्य सीमा का इत्युक्ते वृक्षः, ततः पत्रं पृथक् भवति। इदानीं पश्यन्तु, अयं वृक्षः, इदं पत्रम्, इदानीं संयुक्तमस्ति। पत्रम् एवं पृथक् भवति, तर्हि वृक्षः तथैव अस्ति। तर्हि एतत् बार्डर्, एतत् सीमा अवधिभूतं, लिमिटेशन् इति चिन्तयन्तु। तस्मात् पतति। एवमेव इदानीम् अश्वः बालकः, एवं द्वौ अपि इदानीं गच्छन्तौ स्तः। तत्र इदानीं यः अश्वः अस्ति सः वेगेन धावति, तर्हि बालकः पतति। तर्हि अत्र अस्थिरम् उदाहरणं, नाम यतोहि धावनक्रिया चलति इति कृत्वा। परन्तु बार्डर् किं, सीमा का इत्युक्ते अश्वः, यतोहि अत्र उपविष्टवान् खलु बालकः, एवम् इदानीम् एवं पतति। तर्हि अश्वात् पतति। संयोगपूर्वकः विभागः। विभागः द्विष्ठः, द्वयोरपि पृथक् भावः भवति, परन्तु कस्मात् विभागः इत्युक्ते पर्णस्य वृक्षात् विभागः, बालकस्य अश्वात् विभागः इति। एतद् यद्वर्तते, एतत् स्थिरमपि एकत्र अस्थिरम् इति। एतत्तु तथैव भवति। एतत्तु स्वकीयक्रियां कुर्वद् भवति, परन्तु एतत् पृथक् भवति। इदानीं व्यावहारिकम् उदाहरणं वदामि। गृहे बहवः भवन्ति जनाः, यजमानः भवति, पुत्राः भवन्ति, पुत्र्यः भवन्ति। इदानीम् अविभक्तकुटुम्बम् अस्ति। विवाहः जातः, अपत्यानि जातानि, तर्हि गृहजनः, यजमानः तत्रैव भवति। अन्य गृहाणि कुर्वन्ति, तर्हि तत्र गृहं यद्वर्तते, मूलगृहं, तत्तु तथैव भवति, यजमानः तत्रैव भवति, अन्ये विभक्ताः भवन्ति। तद्वत् गृहात् विभक्ताः। तथा नाम संयोगपूर्वकः विभागः। विभक्ताः के? पुत्रादयः। यजमानः, पिता तत्रैव अस्ति इति एकं व्यावहारिकं यदि स्वीकुर्मः तथा। अतः संयोगपूर्वकः विभागः इत्यत्र यस्मात् विभागो भवति तस्य अवधिभूतस्य कारकस्य अपादानं। यस्मात् विभागः तस्यैव अवधिभूतम् इति उच्यते। यस्मात् इति शब्दस्य यः अर्थः तदेव अवधिभूतं, तदेव अपादानं, तस्यैव पञ्चमी विभक्तिः इति तात्पर्यम्। अवगतं वा? आं महोदय, समीचीनं, धन्यवादः। सत्यम्। अतः विभागः अथवा संयोगः द्विष्ठः। द्वयोः पदार्थयोः मध्ये संयोगविभागौ भवतः, तथापि एकस्मात् विभागो भवति, पृथक् भावः अवश्यं भवति। यस्मात् यस्य पृथक् भावः, यस्मात् इति शब्दस्य यः अर्थः तस्यैव अपादानं भवति इति तात्पर्यम्। तस्य पञ्चमी विभक्तिः भवति इति एतत् मुख्यं सूत्रम्। ध्रुवमपाये अपादानम्। अपायः इत्युक्ते विभागः,
विभागः साधनीयः अस्ति चेत् तत्र अवधिभूतं यद्वर्तते एतदेव मुख्यम्। अवधिभूतम् इति नास्ति चेत् वृक्षात् पर्णं पतति इत्यपि भवेत्, पर्णात् वृक्षः पतति इत्यपि प्रयोगो भवेत्। परन्तु पर्णात् वृक्षः पतति इति प्रयोगः न भवति, यतोहि अत्र स्थिरमस्ति, अवधिभूतमस्ति वृक्षः। अतः तस्मादेव विभागः इति कृत्वा वृक्षस्यैव अपादानसंज्ञा भवति, न तु पर्णस्य। इतोपि कापि जिज्ञासा अस्ति? अवश्यं प्रश्नं पृच्छन्तु, तदा एव स्पष्टता भवति। एवं सन्देशद्वारा अपि प्रष्टुं शक्नुवन्ति अथवा साक्षादपि प्रष्टुं शक्नुवन्ति। महोदय, यस्मात् यः पृथक् भवति तस्य यः आश्रयः सः अवधिभूतम् इति अवगन्तुं शक्यते। सत्यं सत्यं। अस्तु आश्रयोवधिरुद्देश्यसम्बन्धशक्तिरेव वा इति भूषणसारे अस्ति। आश्रयः अवधिः, आश्रयः भवति, इदानीं विभक्तः। आम् आम्। इतोपि एकः, अपाये यद् उदासीनम् इत्यस्य कः तात्पर्यः? अनाश्रयः इत्यर्थः। अनाश्रयः। अस्तु। उदासीनम् इति व्यवहारे उदासीनम् इति भिन्नम्। औदासीन्यम्, उदासीनम्, अनादरः इत्यपि अर्थः भवति। अत्र अनाश्रयः इति। अस्तु, धन्यवादः। प्रकृतधात्वर्थ विभाग अनाश्रयत्वे सति विभागाश्रयत्वम् इति तत् भूषणसारे लक्षणमुक्तं। तत्सर्वं इदानीं मास्तु। अतः पतति इति उत्तरदेशसंयोगानुकूलव्यापारः। उत्तरदेश नाम अधोदेशसंयोगानुकूलव्यापारः। पतति इत्युक्ते अधः एव पतति, नो चेत् उत्पतति इति वक्तव्यम्। अतः पतति इत्युक्ते स्वभावः अधः एव पतति। अतः अधोदेशसंयोगानुकूलव्यापारः इति पत् धातोरर्थः। किम् अधः पतति इत्युक्ते पर्णम् अधः पतति। कस्मात् पतति इत्युक्ते वृक्षात् पतति। अतः वृक्षपर्णयोः संयोगपूर्वकः विभागः। विभागपूर्वकसंयोगः अपि अस्ति, परन्तु अत्र विभागपूर्वकसंयोगः अग्रे आगच्छति, तत् अग्रे वयं पठामः अवश्यम्। ओके, समीचीनं। तर्हि अल्पारम्भः क्षेमकरः इतिवत् अद्य किञ्चित् विलम्बेन आरब्धं। श्वः समये आरम्भं कुर्मः। इतोपि प्रश्नः अस्ति? कापि जिज्ञासा वर्तते?